श्रीमते निगमान्त महादेशिकाय नमः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ज्ञानानन्दमयम् देवम् निर्मलस्फटिकाकृतिम् आधारम् सर्वविद्यानाम् हयग्रीवमुपास्महे। स्वतः सिद्धम् शुद्धस्फटिकमणिभूभृत्प्रतिपटम् सुधासद्रीचीभिर्द्युतिपिरवदात त्रिभुवनम् अनन्तैः त्रय्यन्तैरनुविहित केशाहलहलम् हताशेषावध्यम् हयवदनम् ईडीमहिमः। समाहारः साम्नाम् प्रतिपदम् रुचाम् दामयजुषाम् लयप्रत्यूहानाम् लहरिवितदिर्बोधजलदेहे कदा दर्पक्षुभ्यत् कदककुलकोलाहलभवम् हरतु अन्तर्ध्वान्तम् हयवदनकेशाहलहलः। प्राची सन्ध्या काचिदन्तर्निशायाः प्रज्ञा दृष्टे रञ्जन श्रीरपूर्वा वक्त्रे वेदान् पातु मे वाजिवक्त्रा वागीशाख्या वासुदेवस्य मूर्तिः। विशुद्ध विज्ञान घन स्वरूपम् विज्ञान विश्राणन भद्रदीक्षम् दयानिधिम् देहभृताम् शरण्यम् देवम् हयग्रीवम् अहम् प्रपद्ये। अपौरुषेयैरविवाक्प्रपञ्चैः अद्यापि ते भूतिमदृष्टभारा स्तुवन्नहम् मुक्त इति त्वयैव कारुण्यतो नाथ कटाक्षणीयः। दाक्षिण्यरम्या गिरिशस्य मूर्तिः देवी सरोजासन धर्मपत्नी व्यासादयोऽपि व्यपदेश्य वाचः स्फुरन्ति सर्वे तव शक्तिलेशैः। मन्दो भविष्यन् नियतम् विरिञ्चो वाचाम् निधे वञ्चितभागधेयः दैत्यापनीतान् दययैव भूयोऽपि अध्यापयिष्यो निगमान् न चेत्त्वम्। वितर्कडोलाम् व्यवधूय सत्त्वे बृहस्पतिम् वर्तयसे यथस्त्वम् तेनैव देवत्रिदशेश्वराणाम् अस्पृष्टडोलायितमादिराज्यम्।
अग्नौ समित्ताक्षिषि सप्ततन्तोः आतस्तिवान् मन्त्रमयम् शरीरम् अखण्डसारैर्हविषाम् प्रदानैः नाभ्यायनम् व्योम सदाम् विधत्से यन्मूलमेधृत्प्रतिपादितत्वम् या मूलमाम्नायमहाद्रुमाणा तत्त्वेन जानन्ति विशुद्धसत्त्वाः तामक्षराम् अक्षरमातृकाम् त्वाम् अव्याकृतात् व्याकृतवानसि त्वम् नामानि रूपाणि च यानि पूर्वम् शंसन्ति तेषाम् चरमाम् प्रतिष्ठाम् वागीश्वरत्वाम् त्वदुपज्ञवाचः मुक्तेन्दुनिष्यन्दविलोभनीया मूर्तिम् तवानन्दसुधा प्रसूतिम् विपश्चितश्चेतसि भावयन्ते वेलामुदारामिव दुग्धसिन्धोः मनोगतम् पश्यति यः सदा त्वाम् मनीषिणाम् मानसराजहंसम् स्वयम् पुरोभावविवादभाजः किम् कुर्वते तस्य गिरो यथार्हम् अभिक्षणार्थम् कलयन्ति ये त्वाम् आप्लावयन्तम् विशदैर्मयूखैः वाचाम् प्रवाहैः अनिवारितैस्ते मन्दाकिनीम् मन्दयितुम् क्षमन्ते स्वामिन् भवध्यानसुधाभिषेकात् वहन्ति धन्याः पुलकानुबन्धम् अलक्षिते क्वापि निरूढमूलम् अङ्गेष्विवानन्दतुम् अङ्कुरन्तम् स्वामिन् प्रतीचा हृदयेन धन्याः त्वद्ध्यानचन्द्रोदयवर्धमानम् हमान्दमानन्दपयोधिमन्तक पयोभिरश्नाम् परिवाहयन्ति त्वैरानुभावास्त्वधीनभावाः समृद्धवीर्यास्त्वदनुग्रहेण विपश्चितो नाथ तरन्ति मायाम् वैहारिकीम् मोहनपिञ्चिकाम् ते प्राङ्निर्मितानाम् तपसाम् विपाकाः प्रत्यग्रनिःश्रेयस सम्पदो मे समेति क्षीरम् स्तव पादपद्मे सङ्कल्पचिन्तामणयः प्रणामाः विलुप्तमूर्धन्यलिपिक्रमाणाम् सुरेन्द्रचूडापदलालितानाम् तव दन्द्रिराजीवरजगणानाम् भूयान् प्रसादो मयि नाथ भूयात्
सचित्रभानु प्रकाश निर्धूत तमोनुशङ्काम् पदद्वयीं ते परिचिन्महेन्तः प्रबोधराजीव विपात सन्ध्या त्वत्किङ्करालङ्करणोचितानाम् त्वयैव कल्पान्तरपालितानाम् मञ्जुप्रणातम् मणिनूपुरम् ते मञ्जूषिकाम् वेदगिराम् प्रतीमः सञ्चिन्तयामि प्रतिभादशास्तान् सन्तुक्षयन्तम् समयप्रदीपान् विज्ञानकल्पद्रुमपल्लवाभम् व्याख्यानमुद्रा मधुरम् करम् ते चित्ते करोमि स्फुरिताक्षमालम् सव्येतरम् नाथकरम् त्वदीयम् ज्ञानामृतोदञ्जनलम् पटानाम् लीलाकटी यन्त्रविवाश्रितानाम् प्रबोधसिन्धोः अरुणैः प्रकाशैः प्रवालसङ्घातविवोद्वहन्तम् विभावये देव स पुस्तकम् ते वामम् करम् दक्षिणमाश्रितानाम् तवांसि भित्त्वा विशदैर्मयूखैः सम्पीडयन्तम् विदुषश्चकोरान् निशामये त्वाम् नवपुण्डरीके शरद्घने चन्द्रमिव स्फुरन्तम् दिशन्तु मे देव सदा त्वदीयाः दयातरङ्गानुचरा कटाक्षाः श्रोत्रेषु पुंसाममृतम् क्षरन्तीम् सरस्वतीम् संश्रितकामधेनुम् विशेषवित्पारिषतेषु नाथ विदग्धगोष्ठीः समराङ्गणेषु जिगीषतो मे कवितार्किकेन्द्राणि जिह्वाग्रसिंहासनमभ्युपेयाः त्वाम् चिन्तयन् त्वन्मयताम् प्रपन्नः त्वामुद्गृणन् शब्दमयेन ताम्ना स्वामिन् समाजेषु समेधिषीय स्वच्छन्तवाताहव भक्तशूरः नानाविधानामगतिः कलानाम् न चापि तीर्थेषु कृतावतारः ध्रुवम् तवानाथ परिग्रहायाः नवम् नवम् पात्रमहम् दयायाः अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरन् हृदयम् मदीयम् शङ्काकलङ्कापकमोज्ज्वलानि तत्त्वानि संव्यञ्जितव प्रसादात् व्याख्यामुद्राम् करसरसिजैः पुस्तकम् शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः
अम्लानश्रीः अमृतविशदैरंशुभिः प्लावयन् माम् आविर्भूयात् अनघमहिमा मानसे वागधीशः। वागर्थसिद्धिहेतोः पठत हयग्रीव संस्तुतिम् भक्त्या कवितार्किककेसरिणा वेङ्कटनाथेन विरचितामेता।